अथ मेधा सूक्तम् ओम् मेधा देवी दुषमाणानागाद् विश्वाति भद्रासुमनस्यमाना त्वया दुष्टानुदमाना दुरुक्तान् बृहद्वदेम विदथे सुवीराग त्वया दुष्टरशर्भवति देवि त्वया ब्रह्मा गतश्रीहृतत्वया त्वया दुष्टश्चित्रम् विन्दते वधुतानो दुषस्वद्रविणो न मेधे मेधाम् महीन्द्रो ददातु मेधाम् देवी सरस्वती मेधाम् मे अश्विना गुभावादत्ताम् पुष्करस्रज अप्सरासु च या मेधा गन्धर्वेषु च यन्मनः दैवीम् मेधा सरस्वती सामाम् मेधा सुरभिर्जुषता गस्वाहा आमाम् मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगती जगम्या ऊर्जस्वती पयसा पिन्वमाना सामाम् मेधा स्वप्रदेकादुषन्ताम् मयि मेधाम् मयि प्रजाम् मय्यग्निस्तेजो ददातु मयि मेधाम् मयि प्रजाम् मयीन्द्र इन्द्रियम् ददातु मयि मेधाम् मयि प्रजाम् मयि सूर्यो भ्राजो ददातु ॐ शान्तिः शान्तिः शान्तिः।